श्री गणेशाय नमः। श्री गुरुभ्यो नमः। राष्ट्रीय संस्कृत संस्थानं नवदेहली संस्कृत स्वाध्यायः प्रथमा दीक्षा संभाषणं। रम्या प्रदर्शिनी। पुत्रः: ताता, अद्य प्रदर्शिनीं द्रष्टुं किं नगरं गच्छामः? पिता: प्रदर्शिनी कुत्र आयोजिता अस्ति? किं भवान् स्थलं जानाति? पुत्रः: प्रदर्शिनीस्थलम् अहं जानामि। गृहजनाः सर्वे गच्छामः। अहं 4:30 मम कार्यं समापयामि। गच्छामः। मञ्जुला: ताता, पश्यतु, प्रदर्शिनी विविधवर्णरञ्जितैः दीपैः अलङ्कृता अस्ति। पुत्रः: अन्तः गच्छामः। पश्यतु, दण्डैः विविधविन्यासं कृतवन्तः। माता: अत्र पश्यतु, शलाकाभिः चित्राणि कृतवन्तः। पुत्रः: तत्र गच्छामः। एका पाञ्चालिका तस्याः स्नेहितैः सह क्रीडति। अपरां पश्यतु, सखीभिः सह नृत्यति। अन्या बालकैः युध्यति। पिता: वत्स, प्रदर्शिनीदर्शनार्थं वयं यत् आगतवन्तः तत् सार्थकम् अभवत्। माता: प्रदर्शिनी नूतनोपकरणैः सज्जीकृतवन्तः सन्ति। अस्मिन् वर्षे प्रदर्शिनी समीचीना अस्ति। मञ्जुला: अहो, तत्र पश्यतु अम्बा, देवीं सम्यक् अलङ्कृतवन्तः सन्ति। अहो, अपूर्वं! वर्णोपेतैः दीपैः, अनेकाभिः मालाभिः, पुष्पैः, फलैः, विविधैः शाकैः देव्याः मण्डपः अलङ्कृतः अस्ति। अतः सः द्रष्टुं सर्वेषां मनः आकर्षति। प्रथमं तत्र गच्छामः। माता: सत्यं, तत्र गच्छामः। किञ्चित् कालं स्थित्वा पश्यामः। पुत्र: भवन्तं प्रदर्शिनीविषयं कः उक्तवान्? मम स्नेहिताः सर्वे दृष्टवन्तः। ते माम् उक्तवन्तः। पिता: परश्वः रविवासरः खलु? यदि इच्छन्ति पुनः आगच्छामः। गच्छामः इदानीं। धन्या अस्मि। स्वस्ति।